सेवितं कपित्तजम्बूफलसारभक्षितम् उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वरपादपङ्कजं श्रीराघवं दशरथात्मजमप्रमेयं सीतापतिं रघुकुलान्वयरत्नदीपम् आजानुबाहुं अरविन्ददलायताक्षं रामं निशाचरविनाशकरं नमामि आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्धि रामायणम् ॐ दाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो हनुमत् प्रचोदयात् पुष्पदीकृतवारिशं मसकीकृतराक्षसं रामायणमहाभारतं वन्दे अनिलात्मजम् आञ्जनेयम् अतिपाटलानं काञ्चनाद्रि कमनीयविग्रहं पारिजाता तरुमूलवासिनं भावयामि पवमाननन्दनं भावयामि पवमाननन्दनम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षमन्तारं वन्दे भक्तभयङ्करम् अद्भुतबलरामं हेमशैलाभदेहं नन्दनवनदिशानं ज्ञानिनामग्रगण्यं सकुलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातराजं नमामि ॐ रामदूताय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात्।